सर्वञ्जगजनम् तत्तिष्ठति सर्वञ्जगजनम् तैलमेष्यति सर्वञ्जगजनम् तैवृत्येति त्वम् भूमिरापो नलो निलो नभः त्वम् चत्वारि त्वम् गुणत्रयातीतः त्वम् देहत्रयातीतः त्वम् कालत्रयातीतः त्वम् मूलाधारस्योऽसि नित्यम् त्वम् लक्ष्यत्रयात्मकः त्वाम् योगिनोऽध्यायन्ति नित्यम् त्वम् ब्रह्मा त्वम् विष्णुस्त्वम् रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमास्त्वम् ब्रह्म भूर्भुवस्वरोम् स्वाहा गणादि पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अग्नेन्द्रदर्शितम् कालेन रुद्धम् एतत्तवमतिस्वरूपम् प्रकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् विन्द्रुरुत्तररूपम् नादसंहारम् संज्ञासन्धि श्रेषा गणेशविद्या गणकर्षि निश्चिद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गम् गणपतये नमः वाचमङ्कुशधारिणम् विभ्राणम् मूषकध्वजम् रक्तम् लम्बोदरम् शूर्पाकर्णकम् रक्तवाससम् रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पैकपूरितम् भक्तानुकम् पिनम् देवम् जगत्कारणमच्युतम् आविर्भूतम् च सृष्ट्यादौ प्रकृते पुरुषात्मनम् एवम् ध्यायति यो नित्यम् स योगी योगिनाम् वरः नमो नमः नमो प्राजपतये नमो गणपतये नमः प्रमदपतये नमस्ते नमोदराय कदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः ॐ मेघदन्ताय विद्महे मकरदण्डाय धीमहि तन्नो अग्निः प्रचोदयात् स्वाहा